ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 48 पाठः गतपाठः प्रवृत्तः। अधुना तावत् 48 पाठे अस्माभिः यद्यत् पठितं तदेकवारं स्मरामः। तत्र सर्वादौ आतो धातोः इति सूत्रस्थः विचारः अस्माभिः कृतः। तत्र त्वः श्नः इत्यादयः प्रयोगाः ये श्रूयन्ते सूत्रेषु समासेन पूर्वे त्वो ल्यप् इति, अपि च क्रियादिभ्यः श्न इति न, परन्तु हलः श्नः शानद्धौ इत्यादिषु च तत्र त्वः श्नः इत्यादिषु त्वा श्न एता इति आकारान्तात् परतः शसि वा ङसि वा ङस् प्रत्यये वा परतः तत्र आकारस्य लोपः दृश्यते। सः लोपः तु न स्यात्। कुतः? यतोहि तयोः धातुत्वं नास्ति, अथवा तत्र विद्यमानस्य आकारस्य धातुत्वं नास्ति। तर्हि तत्र तयोः अपि लोपः भवतु इति एतदर्थं तत्र नाम तत्र उक्तम् आतः इति योगविभागात् आतो धातोः आकारलोपः क्वचित्, नाम क्वचिदेव आकारलोपः भवति इति, नाम योगविभागः तत्र क्रियते। आतः इति एकं सूत्रं क्रियते, अपि च धातोः इति सूत्रान्तरं क्रियते इति तत्र अस्माभिः पठितम्। ततः च तत्र अग्रिमं सूत्रं जसि च इति अपि अस्माभिः पठितं। तस्य जसि परतः ह्रस्वान्तस्य अङ्गस्य गुणः भवति इति अर्थः अपि अस्माभिः दृष्टः। प्रथमाविभक्तेः एकवचने तत्र हरिः इति रूपं, द्विवचने हरि इति रूपं, बहुवचने तु हरि जस् हरि अस् इत्यवस्थायां तत्र हरि इत्यत्र यः इकारः तस्य गुणः भवति। अपि च ततः परं तस्य अयादेशः भवति। हर् हर् अय अस् हरयः इति रूपम् अस्माभिः साधितं। तदनन्तरं तत्र ह्रस्वस्य गुणः इति सूत्रान्तरम् अस्माभिः पठितं। ह्रस्वस्य गुणः स्यात् सम्बुद्धौ इति। तत्र एङ्ह्रस्वात् इत्यनेन च यदा गुणानन्तरम् एकारः लब्धः भवति तस्य सः एकारः यः तस्मात् एकारात् परतः विद्यमानस्य सम्बुद्धिवर्णस्य लोपः भवति। हे हरे इति रूपं सिद्ध्यति। द्विवचनस्य द्वितीयाविभक्तेः एकवचने तत्र हे हरे इति रूपं नैव हरिम् इति रूपं द्वितीयविभक्तेः एकवचने, द्विवचने हरि इति, बहुवचने च हरीम् इति रूपम् अस्माभिः साधितं। तृतीयाविभक्तेः प्रसङ्गः तत्र इदानीं तत्र आरब्धः आसीत्। तत्र शेषो घ्यसखि इति सूत्रम् अस्माभिः आरब्धं। तस्य च तत्र पदच्छेदः अस्माभिः कृतः। तत्र यू नैव शेषो घ्यसखि इत्यत्र शेषः इति एकं पदं, घि इति अपरं पदम्, असखि इति अपरं च पदम् इति पठितं। तत्र व्याख्यात्रा च उक्तं यच्च अस्माभिः गतपाठस्य अन्ते पठितं यत् तृतीया एकवचने हरि आ इति स्थिते घिकार्यं वक्षन् घिसंज्ञामाह शेषो घ्यसखिः इति। तत्र यू स्त्र्याख्यौ नदी इत्यतः यू इत्यनुवर्तते इति अस्माभिः पठितं। तस्य विग्रहः अपि दृष्टः। इश्च उश्च
यू इति, अर्थात् इवर्णः उवर्णश्च विवक्षितः भवति यू इत्यनेन। ततः ङितिह्रस्वश्च इत्यतः ह्रस्वः इत्यपि एतत् सूत्रं प्रति अनुवर्तते इति एतावत् पर्यन्तम् अस्माभिः व्याख्यायां पठितम्। अस्य सूत्रस्य अर्थः तु इदानीमग्रे अस्माभिः कर्तव्यः वर्तते, परन्तु ततः पूर्वम् अधुना अस्माभिः अग्रिमः पाठः कः आरभ्यते इत्यपि स्मर्तव्यं। नाम अस्माकं क्रमे पाठसङ्ख्या का इति चेत् अस्माकं क्रमे अजन्तपुल्लिङ्गप्रकरणस्यास्य इदानीं ऊनषष्टितमः पाठः अथवा नवपञ्चाशः पाठः अथवा नवपञ्चाशत्तमः पाठः आरब्धः भवति। समीचीनम्। अग्रिमसूत्रस्य सद्यः आरम्भस्य प्रयोजनम् अस्माकं भवति तत्र हरिणा इत्यस्य प्रयोगस्य सिद्धिः। अतः तदर्थञ्च तत्र घिसंज्ञायाः अपेक्षा भवति। यतोहि आङोनास्त्रियाम् इत्यनेन सूत्रेण तत्र आङः स्थाने अर्थात् टा इत्यस्य स्थाने ना इति आदेशः कर्तव्यः भवति। स च घिसंज्ञकस्य एव भवति। तत्र घिसंज्ञकात् परतः विद्यमानस्य टा इत्यस्य स्थाने एव भवति इति अग्रे पठिष्यते। तदर्थं तत्र घिसंज्ञा ज्ञातव्या वर्तते। नाम घिसंज्ञा कस्य भवति इति। तर्हि अग्रे अनुसरामः। अस्माभिः सूत्रस्य अर्थः ज्ञातव्यः वर्तते। किमुच्यते नाम ङितिह्रस्वश्च ह्रस्वः इत्यनुवर्तते। तदनन्तरं पश्यन्तु, तच्च यूभ्यां प्रत्येकम् अन्वेति इति। ङितिह्रस्वश्च इत्यस्मात् यः ह्रस्वः इति अनुवर्तते सः यूभ्याम् अर्थात् इकारेण उकारेण च सः अन्वेति इति। अर्थात् ह्रस्वः इकारः ह्रस्वः उकारः च इति अर्थः लब्धः भवति सूत्रार्थे। सम्यक्। अग्रे कथयन्नस्ति, उक्तात् नदीसंज्ञकात् अन्यः शेषः। अधुना शेषपदार्थं ज्ञापयन्नस्ति। नाम को नाम शेषः इति। उक्तात् अन्यपदार्थात् उक्तात् नदीसंज्ञकात् अन्यः पदार्थः शेषः भवति इति। यूस्त्र्याख्यौ नदी इति सूत्रेण नदीसंज्ञा उच्यते। तस्य सूत्रस्य अर्थः कः? पश्यन्तु, अत्र अष्टाध्याय्यां यूस्त्र्याख्यौ नदी इत्यतः आरभ्य शेषो घ्यसखि इति सूत्रं यावत् अस्माभिः तत्र यानि सूत्राणि वर्तन्ते तेषां सामान्येन अर्थचिन्तनं कर्तव्यं भवति। यदि अत्रत्य नाम कौमुद्यां अत्रत्यानि यानि उदाहरणानि प्रत्युदाहरणानि च यानि वर्तन्ते तेषाम् अवगमनं यदि अस्माभिः स्थिरतया सम्यक्तया च यदि इष्यते। समीचीनम्। इदानीम् अत्र शेषः अवगन्तव्यः वर्तते। तर्हि शेषः नाम कः इति अस्माभिः अत्र द्रष्टव्यं वर्तते। नाम तत्र उक्तमेव, उक्तात् नाम उक्तः यः विषयः कः? संज्ञाविषयः। तदेव कथयन्, नदीसंज्ञकात् अन्यः यः सः शेषः भवति। तर्हि तदेव अष्टाध्यायीं भवन्तः पश्यन्ति चेत् तत्र प्रथमाध्यायस्य चतुर्थपादस्य तृतीयम् इदं सूत्रं भवति। यूस्त्र्याख्यौ नदी। अस्माभिः च यत् सूत्रं पठ्यमानं वर्तते तत् सूत्रं भवति शेषो घ्यसखि इति सप्तमं सूत्रं। तर्हि ततः पूर्वं तृतीयं चतुर्थं पञ्चमं षष्ठम् इमानि चत्वारि सूत्राणि वर्तन्ते। इमानि चत्वारि सूत्राणि यानि वर्तन्ते तानि सूत्राणि नदीसंज्ञाविधायकानि वर्तन्ते। समीचीनम्। अतः एतेषां सूत्राणां किञ्चित् वयम् अर्थचिन्तनम् अधुना कुर्मः। किञ्चित् यूस्त्र्याख्यौ नदी इति किं कथयति? दीर्घ ईकारान्ताः दीर्घ ऊकारान्ताश्च
नित्यस्त्रीलिङ्गवाचिनः शब्दाः नदीसंज्ञकाः भवन्ति इति यूस्त्र्याख्यो नदी इत्यस्य सूत्रस्य अर्थः भवति। पुनः अवधानं कुर्वन्तु। नित्यस्त्रीलिङ्गाः शब्दाः कीदृशाः? दीर्घ ईकारान्ताः दीर्घ ऊकारान्ताश्च ये वर्तन्ते तेषां नदीसंज्ञा भवति इत्युच्यते। समीचीनं। तदनन्तरम् अग्रिमं सूत्रमस्ति नेयं स्थानावस्त्री इति। तेन कश्चन निषेधः उच्यते। तस्य सूत्रार्थः कः इति चेत् तत्र नाम स्त्रीशब्दं वर्जयित्वा, नाम स्त्रीशब्दं विहाय अन्ये ये ईकारान्ताः ऊकारान्ताः अर्थात् दीर्घ ईकारान्ताः दीर्घ ऊकारान्ताः शब्दाः क्रमशः इयङ् स्थानिनः उवङ् स्थानिनश्च ये भवन्ति। अर्थात् तत्र इयङः स्थानीभूताः अथवा उवङः स्थानीभूताः ये शब्दाः दीर्घ ईकारान्ताः दीर्घ ऊकारान्ताश्च भवन्ति तेषां शब्दानामपि नदीसंज्ञा भवति इति तेन सूत्रेण उच्यते इति सामान्येन तेषाम् अर्थः अस्माभिः तस्य सूत्रस्य अर्थः दृष्टः। तस्य सूत्रस्य उदाहरणानि तु अस्माभिः अग्रे अनुपदमेव द्रक्ष्यन्ते। समीचीनम्। तत्र अग्रिमं सूत्रं भवति वामी इति। तस्य सूत्रस्य अर्थः भवति स्त्रीशब्दं वर्जयित्वा, नाम स्त्रीशब्दं विहाय ईकारान्ताः शब्दाः इयङ् स्थानिनः ऊकारान्ताः च शब्दाः उवङ् स्थानिनः नित्यस्त्रीलिङ्गाः ये वर्तन्ते एवं खलु शब्दाः तादृशाः आम् प्रत्यये परे विकल्पेन नदीसंज्ञकाः भवन्ति। नाम तेभ्यः परतः यदा आम् इति प्रत्ययः भवति तदा तेषां तत्र विकल्पेन नदीसंज्ञा भवति वामी इत्युच्यते। सम्यक्। ङिति ह्रस्वश्च इति अग्रिमं सूत्रं भवति। ङिति ह्रस्वश्च इति सूत्रं किं कथयति इति चेत् तत्र स्त्रीशब्दं वर्जयित्वा यूस्त्र्याख्यौ नदी अपि च तत्र नेयं स्थानावस्त्री नेयं स्थानौ अस्त्री ततः एव अस्त्री इति अनुवर्तते। अर्थात् स्त्रीशब्दं वर्जयित्वा अन्ये ये शब्दाः दीर्घ ईकारान्ताः ऊकारान्ताः च क्रमशः इयङ् स्थानिनः उवङ् स्थानिनः ये भवन्ति नित्यस्त्रीलिङ्गशब्दाः च अपि च ये ह्रस्व ईकारान्ताः भवन्ति ह्रस्व उकारान्ताश्च ये भवन्ति शब्दाः ते तत्रापि नित्यस्त्रीलिङ्गाः शब्दाः तेषां शब्दानां ङित् प्रत्यये परतः विकल्पेन नदीसंज्ञा भवति। अथवा ते शब्दाः ङिति प्रत्यये परतः तत्र नदीसंज्ञकाः भवन्ति इति तस्य ङिति ह्रस्वश्च इत्यस्य सूत्रस्य अर्थः वर्तते। तदनन्तरं शेषो घ्यसखी इति भवति। तर्हि पश्यन्तु तत्र यूस्त्र्याख्यौ नदी इत्यस्मात् सूत्रात् ङिति ह्रस्वश्च इत्येतावत् सूत्रं यावत् इति सूत्रं यावत् तत्र या नदीसंज्ञा उक्ता अथवा क्वचित् निषेधोऽपि उक्तः तं सर्वं समग्रमपि नदीसंज्ञायाः प्रपञ्चं विहाय यः अन्यः विषयः अवशिष्टः सः शेषः भवति इति। समीचीनं। तत्र नित्यस्त्रीलिङ्गशब्दानां तत्रापि दीर्घ ईकारान्तानां दीर्घ ऊकारान्तानाम् अपि च ङिति ह्रस्वश्च इत्यनेन ह्रस्व इकारान्तानामपि ह्रस्व उकारान्तानामपि परन्तु कीदृशानां नित्यस्त्रीलिङ्गशब्दानां ङिति परतः तत्र विकल्पेन नदीसंज्ञा उक्ता। समीचीनम्। तस्मात् अन्यः नाम किमुक्तम् उक्तात् नदीसंज्ञकात् अन्यः शेषः नाम यः विषयः तत्र नान्तर्भूतः सः शेषः वर्तते। अर्थात् दीर्घ ईकारान्तः दीर्घ
ऊकारान्ताः तत्र ह्रस्व इकारान्ताः ह्रस्व उकारान्ताः वा शब्दाः तेषां नदीसंज्ञा उक्ता, परन्तु केवलानां नित्यस्त्रीलिङ्गशब्दानां विषये सः विषयः उक्तः। ह्रस्व इकारान्तेषु ह्रस्व उकारान्तेष्वपि नित्यस्त्रीलिङ्गशब्दानाम् एव तत्र नदीसंज्ञा उक्ता वर्तते। समीचीनम्। इति ह्रस्वश्च इत्यनेन तु विकल्पेन उक्ता वर्तते। तर्हि इदानीम् एतेन सूत्रेण तत्र लिङ्गविशेषः नोच्यते इति अत्र अवधानं कर्तव्यम्। नाम अस्मिन् लिङ्गे एव नित्यस्त्रीलिङ्गत्वमेव न, तथा न। एतेन तु उकारान्ताः शब्दाः इकारान्ताः वा इत्येव उच्यते। आम्, तर्हि अग्रे कथयति। उक्तात् नदीसंज्ञकात् अन्यः शेषः स च यूभ्यां प्रत्येकम् अन्वेति। नाम सः शेषः यूभ्यां, नाम इ अपि च उ एतद् वर्णद्वयं यद्वर्तते अत्र, तेन सह प्रत्येकं नाम उभाभ्यां सह तस्य अन्वयः नाम सम्बन्धः वर्तते इति भावः। अग्रे कथयति। शब्दस्वरूपम् इत्यध्याहार्य यूभ्यां विशेष्यते इति। शब्दस्वरूपम् इति अध्याहारं कृत्वा यूभ्याम् इत्यनेन सह विशेष्यते इति। कः? शेषः। तदन्तविधिः तदाह, नाम तदन्तविधिः अत्र क्रियते। तदाह अनदीसंज्ञौ इत्यादिना। मूले पश्यन्तु सूत्रार्थम्। अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ। एवं खलु? इवर्णः उवर्णः दीर्घोऽपि भवितुमर्हति, प्लुतोऽपि भवितुमर्हति, परन्तु अत्र ह्रस्वयोः एव विषये चर्चा क्रियमाणा वर्तते। नदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ, क्षन्तव्यः, अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ इति। एवं खलु? पूर्वं तदेव ह्रस्व इकारान्तानाम् उकारान्तानां च केवलानां नित्यस्त्रीलिङ्गशब्दानामेव तत्र ह्रस्व इकारान्तानां ह्रस्वोकारान्तानां नित्यस्त्रीलिङ्गशब्दानामेव नीतिपरतः नदीसंज्ञा उक्ता वर्तते। समीचीनम्। इदानीं ये तु स्त्रीलिङ्गे न वर्तन्ते शब्दाः, अथवा नित्यस्त्रीलिङ्गाः न सन्ति ये शब्दाः, इकारान्ताः उकारान्ताः, ये पुल्लिङ्गे वर्तन्ते अथवा नपुंसकलिङ्गे वा वर्तन्ते, एवं खलु? तेषां तु नदीसंज्ञा न सम्भवति। यतः नदीसंज्ञार्थं तु नित्यस्त्रीलिङ्गशब्दाः एव इकारान्ताः उकारान्ताः च अपेक्षिताः वर्तन्ते, वा न वा? तेषां नदीसंज्ञा न भवति। अतः तादृशौ अनदीसंज्ञौ, नाम अनदीसंज्ञा एव शेषपदार्थेन अत्र लभ्यते इति भावः। कथयति। अनदीसंज्ञौ ह्रस्वौ यौ इवर्णो वर्णौ इति। नाम ह्रस्वौ यौ, नाम ह्रस्वः यः इवर्णः, ह्रस्वश्च यः उवर्णः वर्तते, कीदृशः? नदीसंज्ञकः। एवं खलु? कथयति। ह्रस्व तदन्तं सखिवर्जं घिसंज्ञं स्यात् इति। नाम तादृश तदन्तं सखिवर्जं नाम शब्दस्वरूपम् इति भावः। एवं खलु? नाम यस्य अन्ते ह्रस्वः इकारः भवति अथवा यस्य अन्ते ह्रस्वः उकारः भवति, तादृशस्य शब्दस्य घि इति संज्ञा भवति, परन्तु सः शब्दः सखिशब्दः न भवेत्। यतः सखिशब्दः तत्र ह्रस्व इकारान्तः यः वर्तते सः पुल्लिङ्गस्थः भवति। अतः सोऽपि वस्तुतः अनदिसंज्ञकः एव, यतः पुल्लिङ्गस्थः। आम्, यः तु दीर्घः ईकारान्तः शब्दः अस्ति सखी इति, सः तु स्त्रीलिङ्गे भवति, परन्तु ह्रस्वान्तः नाम ह्रस्व इकारान्तः यः शब्दः वर्तते तस्य एवं तस्य नदीसंज्ञा न भवति, परन्तु घिसंज्ञा अपि तस्य न भवतु इति एतदर्थं तत्र
असखी इति प्रतिषेधः इति निषेधः उक्तः। समीचीनं। तर्हि अस्माभिः ज्ञातं नाम ह्रस्व इकारान्ताः शब्दाः, ह्रस्व उकारान्ताः शब्दाः, परन्तु कीदृशाः, ये नदीसंज्ञकाः न सन्ति तेषां गतचतुस्सूत्र्या कया यूस्त्र्याख्यौ नदी इत्यतः आरभ्य ङिति ह्रस्वश्च इति सूत्रं यावत् तैः सूत्रैः तत्र नदीत्वं न प्राप्तं भवति। अतः शेषकोटौ तेषाम् अन्तर्भावः भवति इति कृत्वा शेषो घ्यसखि इत्यनेन सूत्रेण घिसंज्ञा तेषाम् उच्यते इति। सम्यक्। तर्हि घिसंज्ञायाः प्रयोजनमग्रे वक्ष्यते। ततः पूर्वम् अत्र अधुना अस्माभिः तत्र शेषग्रहणं कुतः कृतं वर्तते इत्यस्मिन् विषये विचारणीयं वर्तते। तत्र कथयति मूले शेषः किं मत्यै एतदवगन्तव्यं वर्तते। सूत्रे शेषः इति कुतः उच्यते? शेषः च अस्माभिः ज्ञातः उक्तात् अन्यः शेषः। समीचीनं। यदि शेषः नाम यस्य नदीसंज्ञा एतावता न उक्ता, सः अवशिष्टः यः शब्दः, तादृशः इकारान्तः, तादृशः उकारान्तश्च यः नित्यस्त्रीलिङ्गः नित्यस्त्रीलिङ्गः न भवति। समीचीनं। तर्हि यदि शेषः अत्र नोच्येत तर्हि यः शब्दः तावत् नित्यस्त्रीलिङ्गः वर्तते, मति इति, तस्य अपि इकारान्तत्वात् घिसंज्ञा प्राप्ता स्यात्। यदि घिसंज्ञा प्राप्ता स्यात् तर्हि घिसंज्ञाम् आश्रित्य यानि कार्याणि भवन्ति तानि अपि तत्र प्रवर्तेरन् इति। समीचीनम्। अतः तत्र पृच्छति शेषः किम् इति, नाम शेषः इति कुतः उच्यते इति। तत्र अग्रे कथयति अनदिसंज्ञकत्वविशेषणं किमर्थम् इति प्रश्नः। तदेव अस्य भावः एव एषः वर्तते। नाम शेषशब्देन अत्र गृहीतः कः अर्थः अस्ति अस्माभिः। अनदिसंज्ञकत्वं नाम नदीसंज्ञा येषां शब्दानाम् इकारान्तानाम् उकारान्तानां नास्ति ते खलु गृहीताः। तच्च कुतः उच्यते इति, नाम कुतः शेषपदार्थः ग्राह्यः इति चेत् शेषपदार्थः यदि न गृह्यते तर्हि शेषः यः वर्तते तस्यापि एवं, नाम शेषः यदि नोच्येत तर्हि शेषस्य अस्माभिः घिसंज्ञा इति उच्यमाना वर्तते खलु। तर्हि शेषग्रहणाभावे शेषः यः नास्ति, यः पूर्वमेव परिगणितः वर्तते, तस्यापि घिसंज्ञा पत्तिः इति प्रत्युदाहरणे स्फुटीभविष्यति। समीचीनं। प्रत्युदाह्रियते मत्यै इति। समीचीनं। कथयति शेषग्रहणाभावे ङितिह्रस्वश्च इति नदीत्वपक्षेऽपि घिसंज्ञा स्यात् इति। मतिशब्दः नित्यस्त्रीलिङ्गः भवति, इकारान्तः भवति इति वयं जानीमः। समीचीनं। तत्र मतिशब्दस्य चतुर्थी विभक्तेः एकवचने रूपं भवति मत्यै इति। एवं खलु। पक्षे तत्र अपरमपि रूपं भवति मतये इति। मत्यै मतये इत्येवं रीत्या रूपद्वयं भवति। तत्र अत्र अग्रिमस्य विचारस्य अवगमनात् पूर्वं
अस्माभिः मत्यै इत्यस्यापि रूपसिद्धिः प्रयोगस्य, मतये इत्यस्यापि प्रयोगस्य रूपसिद्धिः वर्तते, ज्ञातव्या। समीचीनम्। आदौ वयं मत्यै इति साधयामः। तत्र मति इति शब्दः चतुर्थी विभक्तेः एकवचने ङे इति प्रत्ययः आगच्छति, मति ए। समीचीनं। गतसूत्रमधुनैव अस्माभिः पठितं खलु, किं ङिति ह्रस्वश्च, तेन सूत्रेण ङिति ङे इति ङित् प्रत्ययः वर्तते, तस्मिन् ङिति परतः तत्र ह्रस्व इकारान्तस्य अस्य मति इति शब्दस्य विकल्पेन नदीसंज्ञा उच्यते। नाम एकस्मिन् पक्षे नदीसंज्ञा भवति, अपरस्मिन् पक्षे नदीसंज्ञा न भवति, अपरस्मिन् पक्षे घिसंज्ञा भवति, शेषोघ्यसखी इत्यनेन। नाम एकस्मिन् पक्षे एव नदीसंज्ञा ङिति ह्रस्वश्च इत्यनेन भवति। समीचीनं। तर्हि तत्र नदीसंज्ञायाः पक्षे नाम ङिति ह्रस्वश्च इत्यनेन नदीसंज्ञा क्रियते। नदीसंज्ञा नन्तरं तत्र आण्नद्याः इति एकं सूत्रं भवति। तेन सूत्रेण नदीसंज्ञकात् मति इति शब्दात् परतः ङे इत्यस्य आडागमः भवति। स च टित्वात् तस्य आद्यवयवत्वेन आगत्य तिष्ठति। का स्थितिः जायते? मति आ ए, आटः कः अवशिष्यते? आ। मति आ ए इत्यवस्थायाम् आ ए इत्येतौ स्तः खलु, अनयोः वृद्धिः भवति। केन? आटश्च इत्यनेन वृद्धिः भवति। आ ए अनयोः स्थाने ऐ इत्येव वृद्धिवर्णः लभ्यते। का स्थितिः जायते? मति ए मति ऐ इति स्थितिः जायते। मति ऐ इत्यवस्थायाम् इको यणचि इत्यनेन सूत्रेण तत्र मति इत्यत्र यः तकारोत्तरवर्ती इकारः वर्तते, तस्य स्थाने यकारादेशः भवति। मत् य ऐ मेलनेन मत्यै इति रूपं तत्र सिद्धं भवति। समीचीनम्। आम्, यस्मिन् पक्षे नदीसंज्ञा न भवति तस्मिन् पक्षे तत्र मति ए इत्यवस्थायां घेर्ङिति इति अग्रे सूत्रम् अस्माभिः पठिष्यते। नाम तस्मिन् पक्षे घिसंज्ञा भवति, एवं खलु, मति इत्यस्य। घेर्ङिति इत्यनेन सूत्रेण तत्र मति इत्यत्र विद्यमानः यः इकारः वर्तते तस्य गुणः भवति। मते ए इति स्थितिः जायते। मते ए इत्यवस्थायां तत्र मते इत्यत्र यः एकारः, तस्य एकारस्य स्थाने अयादेशः एचोयवायावः इत्यनेन सूत्रेण भवति। अतः मत् अय ए मेलनेन मतये इति रूपं तत्र सिद्धं भवति। समीचीनम्। अस्तु, तर्हि पश्यन्तु, ङिति ह्रस्वश्च इत्यनेन विकल्पेन नदीसंज्ञा आसीत्, अतः नदीसंज्ञामाश्रित्य तत्र मत्यै इति रूपं भवति। घिसंज्ञापक्षे तु मतये इति रूपं भवति। अनयोः द्वयोः रूपयोः भवद्भिः तत्र रूपसिद्धिः अपि लिखिता स्यात्, बुद्धौ च स्थापिता स्यात्। ततः परम् इदानीम् अत्र शेषग्रहणं किमर्थम् अस्ति इति यदुच्यमानं वर्तते, तस्य विषयस्यापि स्पष्टता अस्माकं स्यात्। तर्हि तत्र कथयति, शेषः किमिति, अनदिसंज्ञकत्वविशेषणं किमर्थमिति प्रश्नः कथयति। उपरि उक्तं मत्यै कथयति, शेषग्रहणाभावे, नाम यदि शेषग्रहणम् अत्र नोच्येत, ङिति ह्रस्वश्च इति नदीत्वपक्षेऽपि घिसंज्ञा स्यात् इति। नाम शेषग्रहणं यदि अत्र न क्रियते तर्हि तत्र शेषोघ्यसखी नैव ङिति ह्रस्वश्च इत्यनेन विकल्पेन या नदीसंज्ञा कृता, तत्र यस्मिन् पक्षे नदीसंज्ञा विधीयते तस्मिन् पक्षे अपि नदीसंज्ञां प्रबाध्य घिसंज्ञा प्रवर्तेत। सर्वात्मना घिसंज्ञा एव स्यात्, नदीसंज्ञा न स्यात्, एवं खलु। यदि घिसंज्ञा एव स्यात् तर्हि किं स्यात् अग्रे कथयति। ततश्च आणनद्याः आटनद्याः, एवं तस्य पदच्छेदः भवति, अस्माभिः अग्रे पठिष्यते। आणनद्याः इत्याडागमे
वृद्धौ घेर्ङिति इति गुणे नाम तेन का अनिष्टापत्तिः स्यात्। नाम आणनद्याः इत्यनेन आडागमे सति वृद्धौ वृद्धौ नाम वृद्धिः स्यात्। तर्हि वृद्धौ जातायां किं स्यात्? मति आ ऐ, मति आ ए इति खलु स्थितिः वर्तते आडागमे सति आणनद्याः वृद्धौ। तर्हि मति ऐ अग्रे कथयति घेर्ङिति इति गुणे, नाम घेर्ङिति इत्यनेन गुणः स्यात्। अयादेशे तर्हि का स्थितिः स्यात्? नाम गुणानन्तरं का स्थितिः स्यात्? मते ऐ, तदनन्तरम् एकारः यः वर्तते तस्य स्थाने अयादेशः स्यात्। मतय ऐ मेलनेन मतयै इति स्यात् इति भावः। मतयै इत्येव रूपं स्यात्। परन्तु व्याख्यातुः इदं प्रतिपादनं किञ्चित् चिन्तनीयम् इति मम भाति। यतोहि किमुक्तं पूर्वं किं कथयन् अस्ति? शेषग्रहणाभावे ङितिह्रस्वश्च इति नदीत्वपक्षे अपि घिसंज्ञा स्यात्। नाम नदीसंज्ञा आदौ भवति, परन्तु नदीसंज्ञां प्रबाध्यापि तत्र घिसंज्ञा प्रवर्तेत इति खलु उच्यते। तर्हि यदि पक्षद्वयेपि तत्र घिसंज्ञा उच्यमाना अस्ति, तर्हि आणनद्याः इत्यनेन आडागमः कथम्? वानवः आणनद्याः इत्यनेन सूत्रेण आडागमस्य प्रवृत्तिः न स्यात् खलु। तर्हि यतः नदीसंज्ञकात् परतः ङिताम् आडागमः भवति, नाम अत्र ङितः ए इत्यस्य आडागमः भवति। तर्हि शेषग्रहणाभावे यदि नदीसंज्ञा एव नास्ति, तर्हि नदीसंज्ञाम् आश्रित्य प्रवर्तते यः आट्, सः आगमः अपि नात्र स्यात्। यदि सः आडागमः अपि यत्र नास्ति, तर्हि केवलः घेर्ङिति इत्यनेन गुणः वक्तव्यः। गुणे च सति तत्र मते ए अयादेशः मतय ए मतये इति एकमेव रूपं स्यात्। पक्षे मत्यै इति रूपं यद् भवति नदीसंज्ञापक्षे तन्न स्यात् इति वस्तुतः वक्तव्यमिति मम भाति। व्याख्यात्रा तु किं कथं प्रतिपादितमस्ति चेत् आदौ ङितिह्रस्वश्च इत्यनेन तत्र आडागमः, नाम ङितिह्रस्वश्च इत्यनेन नदीत्वपक्षे आडागमः आदौ भवति इति। तदनन्तरं तत्र वृद्धिकार्यमपि जायते। आ ए अर्थात् ङे सकाशात् यः ए लब्धः, एवं खलु। ततः मति ऐ, तदनन्तरम् एषः कथयन् अस्ति यत् घेर्ङिति इति गुणे, नाम तस्मिन् पक्षे अपि घेर्ङिति स्यात्। आमामाम्, अत्र व्याख्यातुः अभिप्रायः कः अस्ति तद् अहं वदामि। इदानीं पुनः श्रूयताम्। नाम शेषग्रहणाभावे संज्ञाद्वयस्यापि समावेशः स्यात्, एवं खलु। नाम शेषग्रहणम् अत्र यदि न कृतं तर्हि तद् स्पष्टम् उक्तं च। नाम शेषग्रहणाभावे ङितिह्रस्वश्चिति नदीत्वपक्षेऽपि घिसंज्ञा स्यात् इति कथयन् अस्ति। नाम शेषग्रहणं तत्र यदि न क्रियते तर्हि तदेव मति इत्यस्य घिसंज्ञा अपि स्यात्। नाम तत्र नदीसंज्ञा अपि भवति, परन्तु नदीसंज्ञापक्षे घिसंज्ञा अपि स्यात्। यतः यदि सर्वात्मना नदीसंज्ञां प्रबाध्य घिसंज्ञां प्रवर्तेत, नदीसंज्ञा एव न स्यात् इति यदि स्यात्, तर्हि तु ङितिह्रस्वश्च इति सूत्रं व्यर्थं स्यात्। अतः तथा नास्ति। अत्र नदीसंज्ञा अपि भवति, परन्तु नदीसंज्ञापक्षे अपि नदीसंज्ञापक्षे घिसंज्ञा अपि स्यात् इति अत्र उच्यमानं वर्तते, एवं खलु। अतः तत्र तर्हि नाम एकस्मिन् पक्षे तर्हि नदीसंज्ञा अपि भवति, घिसंज्ञा अपि भवति, अपरत्र केवला घिसंज्ञा एव भवति विकल्पस्य पक्षद्वये अपि। तर्हि यत्र नदीसंज्ञा अपि वर्तते, घिसंज्ञा अपि वर्तते, तर्हि तत्र नदीसंज्ञाम् आश्रित्य
आण्णद्याः इत्यनेन यः आडागमः भवति सोऽपि प्रवर्तते। अपि च घिसंज्ञाम् आश्रित्य मति इत्यस्य गुणः घेर् ङिति इत्यनेन यः भवति सः अपि प्राप्यते। यतः आट् ङितः विहितः वर्तते, तस्य एव अवयवभूतः सः भवति, यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति न्यायेन। अस्य न्यायस्य अर्थः सामान्येन उच्यते, नाम ये आगमाः यस्य उक्ताः वर्तन्ते तस्य एव अवयवभूताः भवन्ति इति भावः। समीचीनम्। आम्, तर्हि सम्यक् एव अयं विचारः एव अस्माभिः अङ्गीकर्तव्यः, यः व्याख्यात्रा उक्तः। ततश्च आण्णद्याः इति आडागमे वृद्धौ घेर् ङिति इति गुणे अयादेशे मतयै इति स्यात् इति भावः। मतयै इति रूपं स्यात्। मतयै इति रूपं तु अनिष्टं, रूपद्वयमेव अपेक्षितं। नदीसंज्ञापक्षे मत्यै आडागमपक्षे, घिसंज्ञापक्षे मतये गुणे अयादेशे च सति मतये इति रूपमेव, इति रूपद्वयमेव अपेक्षितं। मतयै इति तु अनिष्टं रूपं। तर्हि शेषग्रहण अग्रे कथयति, शेषग्रहणाभावे अपि अस्तु, अग्रे भिन्नः विचारः। भिन्नः नाम एतत् सम्बद्धः एव, परन्तु वक्ष्यते। तर्हि एतदर्थं सूत्रे शेषग्रहणं कर्तव्यम् इति। अन्यथा शेषग्रहणाभावे उक्तः यः विषयः वर्तते गतसूत्रैः, तेषां विषयाणाम् अथवा तत्र ङितिह्रस्वश्च इत्यनेन यः विषयः उक्तः वर्तते घिसंज्ञः सम्बद्धः, तेषां नाम तस्मिन् तस्य सूत्रस्य विषये अपि तत्र घिसंज्ञायाः प्रवृत्तिः स्यात्। शेषग्रहणे सति तु शेषः नाम उक्ताद् अन्यः शेषः नाम ह्रस्व इकारान्तानां ह्रस्व उकारान्तानां नित्यस्त्रीलिङ्गानामेव तत्र घिसंज्ञा उक्ता। ये तु तावत् नित्यस्त्रीलिङ्गाः न वर्तन्ते शब्दाः, लिङ्गान्तरे अपि वर्तन्ते, तेषां तु शेषकोटौ निवेशेन तेषामेव घिसंज्ञा भवति इति उक्ते सति तु तत्र दोषो न भवति। मतयै इति अनिष्टं रूपं तत्र न लभ्यते। समीचीनम् इति। अग्रे इति तु अत्र प्रत्युदाहरणम् अस्माभिः विचारितम्। अत्र अन्येपि सन्ति विचाराः विशिष्टाः। अग्रे किं कथयति तत् पश्यन्तु। इति चेत् शेषग्रहणाभावे अपि, नाम शेषग्रहणं यदि न क्रियते चेदपि तर्हि अपि मत्यै इत्यत्र घिसंज्ञा न भवति। एवं मत्यै इत्यत्र घिसंज्ञायाः प्रवृत्तिः न भवति। कुतः? आकडारादेका संज्ञा इति अनवकाशया नदीसंज्ञया बाधात् इत्युच्यते। पूर्वम् अस्माभिः पठितमेव, भवन्तः स्मरेयुः अपि। तत्र आकडारादेका संज्ञा इत्यत्र एव पठितं, या परा अनवकाशा च इति। नाम या तत्र संज्ञा अष्टाध्यायीक्रमे परत्वं भजते, अथवा या संज्ञा अनवकाशा वर्तते। सम्यक्। तर्हि प्रकृते वस्तुतः परा संज्ञा तु वर्तते घिसंज्ञा एव, पूर्वसंज्ञा वर्तते नदीसंज्ञा ङितिह्रस्वश्च। एवं खलु? यदि नदीसंज्ञका यदि तत्र नदीसंज्ञायाः पक्षे अपि घिसंज्ञायाः प्रवृत्तिः स्यात्, तर्हि नदीसंज्ञायाः प्रयोजनमेव किं? तस्याः तु अन्यत्र अवकाशः नास्ति। तस्याः तु ह्रस्व इकारान्तेषु ह्रस्व उकारान्तेषु तत्र नित्यस्त्रीलिङ्गेषु एव अवकाशः वर्तते। मतीति शब्दश्च नित्यस्त्रीलिङ्गः वर्तते। एवं खलु? इति ह्रस्वश्च इत्यनेन। अतः तस्याः पक्षे अपि यदि घिसंज्ञायाः सङ्क्रमणं स्यात्, तर्हि तस्याः अनवकाशत्वात्
वैयर्थ्यं स्यात् तस्याः तु अन्यत्र अवकाशः एव नास्ति। अतः या अनवकाशः न विद्यते अवकाशः अन्यत्र यस्याः स अनवकाशः अतः अनवकाशः अतः अनवकाशत्वात् प्रकृते तत्र तन्नाम नदी संज्ञा या भवति तस्याः एव प्रवृत्तिः तस्याः एकस्मिन् नाम नदीत्वपक्षे नदीसंज्ञायाः एव प्रवृत्तिः भवति। नदीत्वपक्षे नाम ङिति ह्रस्वश्च इत्यनेन नदीत्वपक्षे घिसंज्ञा न प्रवर्तते। घिसंज्ञा स्वकीयपक्षे प्रवर्तते। नदीसंज्ञायाः पक्षे केवला नदीसंज्ञा एव प्रवर्तते। नाम यदि शेषग्रहणं न क्रियते चेदपि आकडारादेका संज्ञा इत्यनेन अत्र विषयः स्फुटः भवति इति भावः। एवं खलु इत्यत आह अतः कथयति किं कथयति तत् पश्यन्तु। एकसंज्ञा इति मूले पश्यन्तु। एकसंज्ञाधिकारात् सिद्धे नाम आकडारादेका संज्ञा इत्यनेन सिद्धे नाम अनवकाशा या संज्ञा सा एव प्रवर्तते। नदीत्वपक्षे नदीत्वपक्षे घिसंज्ञा न प्रवर्तते इति आकडारादेका संज्ञा इत्यनेन एव नियमितत्वात् शेषग्रहणं स्पष्टार्थम् नाम शेषग्रहणमत्र स्पष्टार्थम् उक्तं वर्तते। स्पष्टतया बोधः स्यात् तत्र च स्पष्टतया बोधायापि एतादृशशब्दानां प्रयोगे तत्र ग्रन्थकारः स्वतन्त्रः भवति। समीचीनम्। नाम सूत्रकारः स्वतन्त्रः भवति। अतः घ्यसखि एतावदेव यदि कथयति स्म तर्हि अपि आकडारादेका संज्ञा इत्यनेन तत्र सखि तत्र मति इत्यादिषु अनवकाशत्वात् नदीत्वपक्षे केवला नदीसंज्ञा एव प्रवर्तते स्म। सखित्वपक्षे विकल्पस्य अपरस्मिन् पक्षे क्षन्तव्य सखित्व इति न घित्व विकल्पस्य अपरस्मिन् पक्षे घिसंज्ञा एव च तत्र प्रवर्तते स्म। अतः तथापि शेषग्रहणमत्र कृतं यदि तर्हि तत् स्पष्टतार्थम् इति उच्यते। समीचीनम्। इति एकस्य प्रत्युदाहरणस्य विषये चर्चा कृता। इदानीम् अग्रे प्रत्युदाहरणान्तरम् उच्यते। किं कथयति पश्यन्तु। ह्रस्वौ किं वातप्रम्ये इति सूत्रार्थं पश्यन्तु। नदीसंज्ञम् अनदिसंज्ञं ह्रस्वौ यौ ईवर्णो वर्णौ इति नाम ह्रस्वौ एव अपेक्षितौ। यदि दीर्घौ स्तः तदा न तदेव कथयति वातप्रम्ये। व्याख्याता कथयति ह्रस्वग्रहणाभावे नाम ह्रस्वग्रहणं यदि अत्र न क्रियेत नाम ङिति ह्रस्वश्च इत्यस्मात् ह्रस्व इत्यस्य शब्दस्य अनुवर्तनं यदि न गृह्येत तत्पदमत्र यदि न स्वीक्रियेत ह्रस्वग्रहणाभावे वातप्रमी ए इति स्थिते। एवं खलु वातप्रमी दीर्घ ईकारान्तः शब्दः एषः भवति। अपि च एषः स्त्रीलिङ्गस्थः शब्दः नास्ति। अग्रे अस्माभिः पठिष्यन्ते दीर्घ ईकारान्तपुल्लिङ्गशब्देषु अयं शब्दः पठिष्यते। समीचीनं। कथयति वातप्रमी ए इति स्थिते दीर्घ ईकारान्तस्यापि घिसंज्ञा स्यात्। अस्यापि घिसंज्ञा स्यात्। एवं खलु। ततः किं स्यात् कथयति अग्रे। ततश्च घेर्ङिति इति गुणे अयादेशे च नाम घेर्ङिति इत्यनेन तत्र गुणः स्यात् तस्य च अयादेशः स्यात्। वातप्रमे ए अर्थात् चतुर्थीविभक्तेः एकवचनम् अपि च तस्य अयादेशः एकारस्य स्थाने ऐ इति स्यात्। वातप्रमय्य ए वातप्रमये इति स्यात्। वातप्रमये इति तु अनिष्टं रूपं तु यण सन्धियुक्तमेव अपेक्षितं। किं वातप्रम्ये इति कथयति। अतः ह्रस्वग्रहणमिति भावः। अतः एव तत्र ह्रस्व ङिति ह्रस्वश्च इत्यस्मात् ह्रस्व इति पदस्य ग्रहणं प्रकृते क्रियते। अतः
तत्र ह्रस्वः यः वर्तते, इकारान्तः उकारान्तश्च शब्दः अनदिसंज्ञकः तस्य एव प्रकृते घिसंज्ञा भवति इति भावः। कथयति मात्र इति मूले पश्यन्तु। यू किं मात्रे, यू इत्यस्य अर्थः स्वीकृतः खलु। इकारान्तः उकारान्तः च यः शब्दः, इश्च उश्च यू इति खलु अस्माभिः अर्थः स्वीकृतः। अतः तत्र कथयति यू नाम ह्रस्व, तत्र यू इत्यस्य यदि स्वीकारः अत्र न स्यात्, नाम यू स्त्रियाख्यो नदी इत्यस्मात् सूत्रात् यू इत्यस्य ग्रहणं यदि अत्र न क्रियेत तर्हि तत्र मात्रे इति नाम मातृति ऋकारान्तः यः शब्दः वर्तते तस्य ऋकारान्तस्यापि शब्दस्य घिसंज्ञा स्यात्। समीचीनम्। कथयति अतः मात्र इति कथयति यू इत्यभावे मातृ ए इति स्थिते ऋकारान्तस्यापि घिसंज्ञायां घेर्ङिति इति गुणे, एवं खलु, नाम ऋकारान्तस्यापि घिसंज्ञा स्यात्, तेन घेर्ङिति इत्यनेन गुणः स्यात्। अकारे रपरत्वे, एवं खलु, नाम गुणत्वेन कः वर्णः लभ्येत अ इति, कस्य स्थाने, ऋवर्णस्य स्थाने, स च रपरः सन् प्रवर्तेत उरण् रपरः इत्यनेन। तर्हि तत्र मातर् ए कथयति अग्रे मातरे इति स्यात्, नाम इति अनिष्टं रूपं स्यात् चतुर्थी विभक्तेः एकवचने ङिति परतः, नाम ङिति ङे इति प्रत्यये परतः इति कथयति। अतः इदुतौ इति भावः, अर्थात् अत एव तत्र यू अर्थात् इदुतौ, यू इत्यस्य कः अर्थः, इदुतौ नाम इकारः उकारश्च। अतः एव यू इत्यस्य अत्र अनुवर्तनं भवति, तस्य ग्रहणम् अत्र क्रियते इति। समीचीनम्। अग्रे कथयन्नस्ति किं, वस्तुतस्तु इदुतौ इति व्यर्थमेव, नाम यू स्त्रियाख्यौ नदी इत्यस्मात् सूत्रात् यू इत्यस्य अनुवर्तनं विधाय तस्मात् इकारान्त, तस्मात् ई शब्दस्य अथवा ऊ शब्दस्य अर्थग्रहणं यदस्माभिः अत्र कृतं तद्वस्तुतः व्यर्थमेव इति कथयति। कुतः व्यर्थम् इति चेत् तदपि अग्रे प्रतिपादयन्नस्ति। मात्रे इत्यत्र ऋकारान्तस्य, नाम कुतः व्यर्थमस्ति तत् कथयति। मात्रे इत्यत्र यतः यू इति न गृह्येत तर्हि मातरे इति रूपं स्यात्, अनिष्टं रूपं स्यात् इति खलु अस्माभिः प्रतिपादितमस्ति अधुनैव। तद्विषये कथयति। मात्रे इत्यत्र ऋकारान्तस्य घित्वे अपि, नाम तस्य यदि ऋकारान्तस्य मातृ इति शब्दस्य अपि घी संज्ञा यदि स्यात् यू इत्यस्य ग्रहणाभावे तर्हि अपि कथयति घेर्ङिति इति गुणो न भवति, नाम घेर्ङिति इत्यनेन सूत्रेण गुणः न भवति। या च आपत्तिः अस्माभिः पूर्वं प्रतिपादिता सा आपत्तिः वस्तुतः अत्र नास्ति, गुणः न भवति। कुतः कथयति ऋतो ङि सर्वनामस्थानयोः इत्यत्र ङि ग्रहणात् ज्ञापकात्, नाम घेर्ङिति इत्यनेन गुणः न भवति अत्र, नाम गुणः कुतः न भवति तत्र ऋतो ङि सर्वनामस्थानयोः इति सूत्रं तत्र ज्ञापकं भवति। कथं ज्ञापकं भवति तद् कथयति। तद्धि मातरि इत्यादौ सप्तम्येकवचने गुणार्थम् इति, नाम ऋतो ङि सर्वनामस्थानयोः इत्यनेन ङि प्रत्ययः इति यदा परतः भवति अथवा सर्वनामस्थानसंज्ञकः प्रत्ययः यदा परतः भवति तदा मातृ इत्यत्र यः ऋवर्णः वर्तते तस्य स्थाने गुणः भवति, सम्यक् इति तेन उच्यते। तर्हि ऋवर्णस्य स्थाने अ इति रपरः सन् प्रवर्तते, मातर् इ मातरि इति रूपं वयं साधयामः। समीचीनं। कथयति
गुणार्थं तत्सूत्रं ऋतोऽग्नि सर्वनामस्थानयोः इति सूत्रम् आरभ्यते। कथय ऋकारान्तस्यापि घित्वे तु घेर्ङिति इत्येव गुणसिद्धौ किं तेन इति। नाम यदि ऋकारान्तस्य शब्दस्यापि घिसंज्ञा स्यात् तर्हि तु घेर्ङिति इत्यनेन एव तत्रापि गुणसिद्धिः भवति स्म। नाम सप्तमी विभक्तेः एकवचने अपि गुणसिद्धिः भवति स्म। तस्मात् मातरि इत्यादीनि रूपाणि सिद्ध्यन्ति स्म। अतः तत्र तेषां रूपाणां सिद्धिस्तु भवति स्म एव। अतः किं तेन अर्थात् तर्हि घेर्ङिति इत्यनेन एव सिद्धे पुनः तत्र ऋतोऽग्नि सर्वनामस्थानयोः इति यत् सूत्रं तस्य सूत्रस्य तेन सूत्रेण तत्र प्रयोजनं किं तेन सूत्रेण तत्र यत्किमपि प्रयोजनं न तर्हि स्यात्। परन्तु ऋतोऽग्नि सर्वनामस्थानयोः इत्यत्र ङिग्रहणमेव ज्ञापकं भवति यत् तत्र मातृ इति शब्दः यः वर्तते तस्य घेरङिति इत्यनेन सूत्रेण गुणः भवितुं नार्हति। यदि भवति स्म तर्हि सप्तमी विभक्तेः एकवचने अपि भवति स्म तर्हि तु ङि इत्यस्य ग्रहणमेव न कर्तव्यं भवति स्म, सर्वत्र तर्हि गुणः भवति स्म। अतः तद् ज्ञापकं भवति यत् इकारान्तानाम् उकारान्तानामेव तत्र ह्रस्वान्तानां घिसंज्ञा भवति। तदितरवर्णान्तानां यथा ऋवर्णः वर्तते ऋवर्णान्तस्यापि तत्र घिसंज्ञा न भवति इति तत्र ज्ञापकं भवति। समीचीनं। ऋतोऽग्नि सर्वनामस्थानयोः इति च सूत्रम् अस्माभिः अनुपदमेव अग्रे पठिष्यते। अस्मिन् प्रकरणे एव तत्सूत्रमपि अस्माभिः सम्मुखीकरिष्यते। समीचीनम्। आम्, तर्हि तत्र एतावता शेषो घ्यसगि इत्यनेन सूत्रेण घिसंज्ञा केषां भवति इति अस्माभिः पठितं वर्तते। तत्र तन्नाम तस्य सूत्रस्य यत् मुख्यं प्रयोजनं वर्तते तत्तु तत्स्थलं तु वस्तुतः अधुना अस्माकं पुरतः अत्र उपस्थितं भवति। सम्यक्। नाम घीसंज्ञाम् आश्रित्य येन कार्यं क्रियते तत् सूत्रम् इदानीम् अग्रे उच्यते। तद्धि एवम् आङ्गोणास्त्रियाम् इति वर्तते। समीचीनं। सूत्रे प्रथमं पदं भवति आङ्गः, द्वितीयं पदं भवति ना, तृतीयं पदं भवति अस्त्रियाम् इति। तत्र आङ्गः इति आङ् इति शब्दस्य षष्ठ्यन्तं पदं भवति। षष्ठीविभक्तेः एकवचनान्तं पदं भवति। ना इति तु लुप्तप्रथमाकं भवति। तत्र प्रथमाविभक्तेः लोपः जातः भवति। वस्तुतः ना इति तत्र आकारान्तस्य प्रथमाविभक्तेः एकवचनान्तमेव अस्माभिः ग्राह्यम्। समीचीनं। ततः अस्त्रियाम् इति तृतीयः शब्दः भवति। तत्र न स्त्री अस्त्री तस्याम् अस्त्रियाम् इत्येवं रीत्या विग्रहः क्रियते। समीचीनम्। अत्र सूत्रे किं किम् अनुवर्तते तद्द्रष्टव्यं। सम्यक्। व्याख्यात्रा अग्रे वक्ष्यते। अग्रे वस्तुतः सः कथयन्नस्ति घेः परस्य नाम सूत्रार्थमादौ कथयन्नस्ति। ततः कथयति सूत्रार्थं यद्यपि वयं द्रक्ष्यामः पश्चात्, परन्तु किम् अत्र अनुवर्तते तदादौ पश्यामः। तद्दृष्ट्वैव सूत्रार्थं प्रति गच्छामः। तदर्थं व्याख्याता अग्रे कथयन्नस्ति अच्च घेः इत्यतः घिग्रहणानुवृत्तेरिति भावः इति। पश्यन्तु, सप्तमाध्यायस्य तृतीयपादस्य 20-विंशत्युत्तरशततमं सूत्रमिदं भवति। समीचीनम्।
तत्र अयं कथयन्नस्ति यत् अच्छघेः इत्यस्मात् सूत्रात् घि इत्यस्य ग्रहणं भवति, घि इत्यस्य अनुवर्तनं भवति इति भावः। सम्यक्। अतः सूत्रार्थः एवम् आगच्छति। मूले पश्यन्तु, घेः परस्य घिः नाम कः इति च अस्माभिः दृष्टं। घिसंज्ञा अस्माभिः सम्यक् ज्ञाता वर्तते। शेषो घ्यसखि, तत्र च शेषपदार्थः कः वर्तते इत्यपि अस्माभिः विस्तरेण ज्ञातं वर्तते। अतः अग्रे च अष्टाध्यायी क्रमेण इमानि सूत्राणि यानि सन्ति, यूस्त्र्याख्यो नदी इत्यादीनि, तत्र यूस्त्र्याख्यो नदी नियमं स्थानावस्त्री वामी ङितिह्रस्वश्च, इमानि च अग्रे अस्माभिः अनुपदं पठिष्यन्ते। प्रक्रियाक्रमानुरोधेन घिसंज्ञायाः आदौ आवश्यकता अनुभूता, अतः घिसंज्ञाविधायकं सूत्रम् आदौ दीक्षितेन अत्र उपात्तम् इति भावः। समीचीनम्। आं, तर्हि घेः परस्य नाम घिसंज्ञकः यः शब्दः, तस्मात् परस्य, तत्र आङ् ना स्यात्, नाम आङ् इति यः वर्तते तस्य स्थाने ना इति आदेशः भवति अस्त्रियाम् इति। आङ् न अस्त्रियाम्, एवं खलु इति उच्यते। परन्तु एषा व्यवस्था स्त्रीलिङ्गेन भवति इति भावः। स्त्रीलिङ्गभिन्नलिङ्गे एव भवति इत्यर्थः। सम्यक्। तस्य प्रत्युदाहरणे इतोपि स्फुटीकरणं भविष्यति। अत्र हरिणा इति रूपम् अग्रे साधनीयं वर्तते। तत्र रूपसिद्धिम् आदौ व्याख्याता कुर्वन्नस्ति, तदनन्तरं कथयिष्यति यत् आङ् इति किम् अस्ति। वस्तुतः यथा ग्रन्थक्रमानुरोधेन यदि सः अग्रे गच्छति तर्हि तु आङ् इति नाम कः अत्र, सः तेन आदौ वक्तव्यः। आङ् इति टासंज्ञा प्राचाम् इति उक्तवान् अस्ति मूले। नाम टा इति यः प्रत्ययः तृतीया विभक्तेः एकवचने भवति, तस्य संज्ञा, तस्य नाम इदं भवति आङ् इति, प्राचाम् आचार्याणां मते इति भावः। समीचीनं। ततः अग्रे अत्र एतं विषयं व्याख्याता यद्यपि पश्चात् कथयिष्यति, हरिणा इति रूपस्य सिद्धिं सः आदौ कुर्वन्नस्ति। तर्हि हरि टा इति खलु स्थितिः वर्तते। हरि आ, एवं खलु। तत्र कथयन्नस्ति नादेशे, अर्थात् आङ् ना स्त्रियाम् इत्यनेन सूत्रेण टा स्थाने अथवा टा इत्यस्य लब्धः यः वर्तते आ, तस्य स्थाने। सम्यक्। नादेशे नाम ना इति आदेशः क्रियते। का स्थितिः जाता? हरिना इति जातम्। अग्रे कथयति अट्कुमाङ् इति णत्वं, नाम अट्कुमाङ् व्यवायेपि इत्यनेन सूत्रेण णत्वं भवति, हरिणा इति सिद्धं भवति। एवं खलु। अग्रे कथयति ननु आङ् विहितः न भावः कथं टा इत्यस्य स्यादित्यतः, नाम आङ् स्थाने टा विहितः आङ् स्थाने खलु न इति विहितः वर्तते, सः टा इत्यस्य स्थाने कथं वा बहुद्भिः विधीयते इत्यत आह। किमाह? आङ् इति। मूले पश्यन्तु, आङ् इति प्राचां, टा संज्ञा प्राचां, व्याख्याता कथयति प्राचामाचार्याणां शास्त्रे संज्ञिता इत्यर्थः। नाम आङ् इति यन्नाम वर्तते तन्नाम टा इत्यस्य भवति। टा इत्यस्य कृते तृतीया विभक्तेः एकवचने टा इति यः प्रत्ययः सूत्रकारेण परिकल्पितः वर्तते, तस्य कृते आङ् इति नाम तत्र प्राचीनैः आचार्यैः कैश्चित् दत्तं वर्तते। तच्च नाम सूत्रकारेण अत्र यथावत् गृहीतमपि वर्तते। सम्यक्। अतः प्रकृते तत्र हरिणा इति एतद्रूपं सिद्धं भवति। एवं खलु। सन्ति अत्र अन्यानि अपि प्रत्युदाहरणानि। तानि प्रत्युदाहरणानि नैव, एकमेव प्रत्युदाहरणम् अत्र अवशिष्टं वर्तते।
किं तत्र मत्येति तस्य प्रत्युदाहरणस्य विषये वयम् अग्रिमे पाठे चर्चां करिष्यामः। अद्यतनपाठे तावत् एतावानेव विषयः अत्र अस्माभिः चर्च्यते। अत्रैव मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र अजन्तपुल्लिङ्गप्रकरणस्य अस्माकं क्रमे ऊनषष्टितमः पाठः अथवा 49 पाठः समाप्तिं गतः। नमः सर्वेभ्यः श्रोतृभ्यः।